श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरं शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम्
सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम्। त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात्। श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम्
पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्
श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम् श्रीवेङ्कटेशस्य नाम्नामष्टोत्तरम् शतम् पठताम् शृण्वताम् भक्त्या सर्वाभीष्टप्रदम् शुभम् त्रिसन्ध्यम् यः पठेन्नित्यम् सर्वान् कामानवाप्नुयात् श्रीवेङ्कटेशाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्